लक्ष्मीस्तोत्रम् श्रीगणेशाय नमः ॐ अस्य श्रीसिद्धिलक्ष्मीस्तोत्रस्य हिरण्यगर्भर्षिः अनुष्टुप्छन्दः सिद्धिलक्ष्मीर्देवता मम समस्त दुःखक्लेशपीडा दारिद्र्यविनाशार्थम् सर्वलक्ष्मीप्रसन्नकर्णार्थम् महाकाली महालक्ष्मी महासरस्वती देवता देवताप्रीत्यर्थम् च सिद्धिलक्ष्मी स्तोत्र जपे विनियोगः ॐ सिद्धिलक्ष्मी अङ्गुष्ठाभ्याम् नमः ॐ व्रीम् विष्णुहृदये तर्जनीभ्याम् नमः ॐ क्लीम् अमृतानन्दे मध्यमाभ्यां नमः ॐ श्रीं दैत्यमालिनी अनामिकाभ्यां नमः ॐ तम् तेजः प्रकाशिनी कनिष्ठिकाभ्याम् नमः ॐ ह्रीं क्लीं श्रीं ब्राह्मी वैष्णवी माहेश्वरी करतल करपृष्ठाभ्याम् नमः हृदयारिन्यासः ॐ सिद्धिलक्ष्मी हृदयाय नमः ॐ ह्रीं वैष्णवी शिरसे स्वाहा ॐ क्लीम् अमृतानन्दे शिखायै वौषट् ॐ श्रीं दैत्यमालिनी कवचाय ॐ तं तेजः प्रकाशिनी नेत्रद्वयाय वौषट् ॐ ह्रीं क्लीं श्रीं ब्राह्मीं वैष्णवीम्भट् अथ ध्यानम् ब्राह्मीं च वैष्णवीं भद्राम् षड्भुजां च चतुर्मुखाम् त्रिनेत्राञ्च त्रिशूलाञ्च पद्मचक्र गदाधराम् पीताम्बरधराम् देवीम् नानालङ्कारभूषिताम् तेजत्पुञ्जधराम् श्रेष्ठाम् ध्यायेद्बालकुमारिकाम् ओङ्कार लक्ष्मीरूपेण विष्णो हृदयमव्ययम् विष्णुमानन्दमध्यस्थम् भ्रीङ्कारबीजरूपिणी ॐ क्लीं अमृतानन्द भद्री सत्य आनन्ददायिनी ॐ श्रीं दैत्यभक्षरदाम् शक्ति मालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी वरदा शुभकारिणी ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी कार ब्रह्मरूपेण ओङ्कारम् विष्णुमव्ययम् सिद्धिलक्ष्मि परालक्ष्मि लक्ष्य लक्ष्मि नमोऽस्तु ते चंद्र कोटि समप्रभम् तन्मध्ये निकरे सूक्ष्मम् ब्रह्मरूप व्यवस्थितम् ओङ्कार क्रियते सुखसंपदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके प्रथमे त्रयम्बिका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्ग त्रिशूला दशमे देव देवता, एकादशे द्वादशे ललितात्मिका एतत् स्तोत्रम् पठन्तस्त्वाम् स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्याविचारणा एकमासं द्विमासम् वा त्रिमासं च चतुर्थकम् पञ्चमासं च षण्मासम् त्रिकालम् यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःखदरिद्राभयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः अलक्ष्मीर्लभते लक्ष्मी मपुत्रः पुत्रमुत्तमम् पुत्र धन्यम् यशस्य मायुष्यम् वह्नि चौरभयेषु च भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे सङ्ग्रामे रिपु सभास्थाने श्मशाने च रागे हारिबन्धने अशेष भयसम् सिद्धि लक्ष्मीम् जपेन्नरः ईश्वरेण कृतम् स्तोत्रम् प्राणिनाम् हितकारणम् स्तुवन्ति ब्राह्मणा नित्यम् दारिद्र्यम् न च वर्धते या श्रीपद्मवने कदम्ब शिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च यूपस्थिते शङ्खे देवकुले नरेन्द्र भवनी तटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला श्रीब्रह्माण्डपुराणे संवादे दारिद्र्यनाशनम् सिद्धिलक्ष्मीस्तोत्रम् सम्पूर्णम्